भगवते वासुदेवाय। अथैकत्रिंशोऽध्यायः। श्रीभगवानुवाच कर्मणा दैवनेत्रेण जन्तुर्देहोपपत्तये स्त्रियाः प्रविष्ट उदरं पुंसो रेतः कणाश्रयः कलिलं त्वेकरात्रेण पञ्चरात्रेण बुद्बुदं दशाहेन तु करकन्धोः पेषण्डं वा ततः परं मासेन तु शिरोद्वाभ्यां बाह्वङ्ग्र्याद्यङ्गविग्रहः नखलोमस्थि चर्माणि लिङ्गच्छिद्रोद्भवस्त्रिभिः चतुर्भिर्धातवः सप्त पञ्चभिः क्षुत्रडुद्भवः षड्भिर्जरायुणावीतः कुक्षौ भ्राम्यति दक्षिणे मातुर्जग्धान्नपानाद्यै रेधद्धातुरसम्मति शेते बिड्मूत्रयोर्गर्ते स जन्तुर्जन्तुसम्भवे क्रमविच्छत सर्वाङ्गः सौकुमार्यात् प्रतिच्छडम् मूर्छामाप्नोत्युरुक्लेशस्तत्रत्यैः क्षुदितैर्मुहुः कटुतीक्ष्णोष्णलवण रुक्षाम्लादिविरुल्बणैः मात्रभुक्तैरुपस्पृष्टः सर्वाङ्गोत्थितवेदनः उल्बेन संवृतस्तस्मिन् नन्त्रैश्च बहिरावृतः आस्ते कृत्वा शिरः कुक्षौ भुग्नपृष्ठशिरोधरः अकल्पः स्वाङ्गचेष्टायां शकुन्त इव पञ्जरे तत्र लब्धस्मृतिर्दैवात् कर्म जन्मशतोद्भवम् स्मरन् दीर्घमनुच्छ्वासं शर्म किं नाम विन्दते आरभ्य सप्तमान् मासाल् लब्धबोधोऽपि वेपितः नैकत्रास्ते सोऽतिवातैर्विष्ठा भूरिव सोदरः नाथिमान् ऋषिरभीतः सप्तबद्धिः कृताञ्जलिः स्तुवीत तं विक्लवया वाचा येनोदरेऽर्पितः जन्तुर्वाच तस्योपसन्नमवितुं जगदिच्छयात् नानातनोर्भुवि चलच्चरणारविन्दम् सोऽहं व्रजामि शरणं ह्यकुतो भयं मे येनेद्रसि गतिरदर्शे सतोऽनुरूपा यस्त्वत्र बद्ध इव कर्मभिरावृतात्मा भूतेन्द्रियाशयमयीमवलम्ब्य मायाम् आस्ते विशुद्धमविकारमखण्डबोध मातप्यमान हृदये वसितं नमामि यः पञ्चभूतरचिते रहिता शरीरे छन्नो यथेन्द्रियगुणार्थचिदात्मकोऽहं तेनाविकुण्ठमहिमानमृषिं तमेनं वन्दे परं प्रकृतिपूरुषयोः पुमांसम् यन्माययोर्गुणकर्मनिबन्धनेऽस्मिन् सांसारिके पथिचरस्तदभिश्रमेण नष्टस्मृति पुनरयं प्रवृणीत लोकं युक्त्या कया महदनुग्रहमन्तरेण ज्ञानं यदि तद् ददात् कतमः सदैवस्त्रैकालिकं विस्थिरचरेष्वनुवर्तितांसः तं जीवकर्मपदवीमनुवर्तमानास्तापत्रयोपशमनाय वयं भजेम देहन्यदेहविवरे जठराग्निनाशक बिड्मूत्रिकूपपतितो व्रसतप्तदेहः इच्छन्नितो विवसुतं गणयन् स्वमासान् निर्वास्यते कृपणधीर्भगवन् कदानु येनेद्रसीं गतिमसौ दशमास्य ईश सङ्ग्राहितः कुरुदयेन भवादशेन स्वयनैव तुष्यति कृतेन सदेन नाथः को नाम तत्प्रतिविनाञ्जलिमस्य कुर्यात् पश्यत्ययं दशडयाननुसप्तबद्धिः शारीरके दमशरीर्यपरः स्वदेहे यश्चष्टया सन्तमहं पुरुषं पुराणं पश्ये बहिर्हृदि च चैत्यमिव प्रतीतम् सोऽहं वसन्नपि विभो बहुदुःखवासं गर्भान्न निर्जिगमिषे बहिरन्धकूपे यत्रोपयातुमुपसर्पति देवमाया मिथ्यामतिर्यदनुसंसृति चक्रमेतत् तस्मादहं विगतविक्लव उद्धृस्य आत्मानमासु तमसा सुहृदात्मनैव भूयो यथा व्यसनमेतदनेकरन्ध्रं मा मे भविष्यदुपसादित विष्णुपादः कपिलुवाच एवं कृतमतिर्गर्भे दशमास्यास्तु वनऋषिः सद्यः क्षिपत्यवाचीनं प्रसूत्यैषोति मारुतः तेनावशिष्टः सहसा कृत्वा वाक्षिरातुरः
विनिष्क्रामति कृच्छ्रेण निरुच्छ्वासो हतः स्मृतिः पतितो भुव्यसमुद्रे विष्ठा भूरिव चेष्टते रोरुयति गते ज्ञाने विपरीतां गतिं गतः परच्छन्दं न विदुषा उस्यमाढो जनेन सह अनभिप्रेतमापन्नः प्रत्याख्यातुमनीश्वरः शायितो शुचिपर्यङ्के जन्तुः स्वेदजदूषिते नेशः कण्डूयनेङ्गाना मासेनोत्थानचेष्टने तुदन्त्या मत्वचं दंशा मस्का मत्कोणादयः रुदन्तं विगतज्ञानं क्रमिकं यथा इत्येवं शैशवं भुक्त्वा दुःखं पौगण्डमेव च अलब्धाभीप्सितो ज्ञाना दिग्धमन्युः शुचार्पितः सह देहेन मानेन वर्धमानेन मन्युना करोति विग्रहं कामी कामिष्वन्ताय चात्मनः भूतैः पञ्चभिरारब्धे देहे देह्यबुधो सकृत् अहं ममेत्य सद्ग्राहः करोति कुमतिर्मतिं तदर्थं कुरुते कर्म यद्बद्धो याति संस्कृतिं यो नु याति ददत्क्लेशम् अविद्याकर्म बन्धनः यद्यसद्भिः पथि पुनः शिष्णोदरकृतोद्यमैः आस्थितो रमते जन्तुस्तमो विशति पूर्ववत् सत्यं शौचं दया मौनं बुद्धि श्रीर्हीर्यशः क्षमा शमोदमो भगश्चेति यत्सङ्गाद्याति संशयं ते स्वशान्तेषु मूढेषु खण्डितात्मसु साधुषु सङ्गं न कुर्याच्छोच्येषु योषित् क्रीडा मृगेषु च न तथास्य भवेन्मोहो बन्धश्चान्यप्रसङ्गतः योषित् सङ्गाद्यथा पुंसो यथा तत्सङ्गी सङ्गतः प्रजापतिः स्वं दुहितरं दृष्ट्वा तद्रूपधर्षितः रोहिद्भूतां सोऽन्वधाव दृक्षरूपी हतत्रपः तत्सृष्टसृष्टिसृष्टेषु कोऽन्वखण्डितधीः पुमान् ऋषिं नारायणमृते योऽसिन्मय्येह मायया बलं पश्य मायायाः श्रीमया जयिनो दिशां या करोति पदाक्रान्तान् भ्रूविजृम्भेण केवलम् सङ्गं न कुर्यात् प्रमदासु जातु योगस्य पारं परमारुरुक्षुः मत्सेवया प्रतिलब्धात्मलाभो वदन्ति या निर्यद्वारमस्य योपयाति शनैर्माया यो सिद्धेव विनिर्मिता तामीचेतात्मनो मृत्युं प्रणैः कोपमिवाव्रतं या मन्यते पतिं मोहान् मनमायां रसभायतीं स्त्रीत्वं स्त्रीसङ्गतः प्राप्तो वित्तापत्यग्रहप्रदं तामात्मनो विजानीयात् पत्यपत्यगृहात्मकं दैवोपसादितं मृत्युं प्रगयोर्गायनं यथा देहेन जीवभूतेन लोकान् लोकमनुव्रजन् भुञ्जान् एव कर्माणि करोत्यविरतं पुमान् जीवो ह्यस्यानुगो देहो भूतेन्द्रिये मनोमयः तन्निरोधोऽस्य मरण माविर्भावस्तु सम्भवः द्रव्योऽपि लब्धिस्थानस्य द्रव्येच्छा योग्यता यदा तत्पञ्चत्वमहं माना दुत्पत्तिर्द्रव्यदर्शिनं यथा क्षणो द्रव्यावयव दर्शिना योग्यता यदा तदैव चक्षुषु द्रष्टृत्वायोगितानयोः तस्मान्न कार्यः सन्त्रासो न कार्पण्यं न सम्भ्रमः बुद्ध्वा जीवगतिं धीरो मुक्तसङ्गश्चरेदिह सम्यक् दर्शनया बुद्ध्या योगवैराग्ययुक्तया मायाविरचिते लोके चरेण्यस्य कलेवरम्। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेयोपाख्याने जीवगतिर्नामैकत्रिंशोऽध्यायः। श्रीकृष्णार्पणमस्तु।